ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः, गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। निधाय हृदि विश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः। अखिलागमसञ्चार श्रीकृष्णाख्यं परं महः ध्यात्वा गोवर्धनसुधीस्तनुते न्यायबोधिनीम्। अत्र पूर्वपक्षीयव्याप्तिस्तु साध्याभाववदवृत्तित्वम् अस्यापि विवरणं जातं। तस्य अर्थस्तु साध्यतावच्छेदकसम्बन्धावच्छिन्न साध्यतावच्छेदकावच्छिन्न प्रतियोगिताक प्रतियोगितावच्छेदकसम्बन्धावच्छिन्न प्रतियोगितावच्छेदकावच्छिन्न वैयधिकरण्यावच्छिन्न अभाववन्निरूपित हेतुतावच्छेदकसम्बन्धावच्छिन्न वृत्तित्वावच्छिन्न प्रतियोगिताको भावः इति निष्कृष्टमत्र उच्यते। साध्याभाववदवृत्तित्वम् इति सामान्यतया नाम साध्याभावनिष्ठ आधेयतानिरूपित अधिकरणतावन्निष्ठ अधिकरणतानिरूपित आधेयत्व अभावः इति तस्य सामान्यतया अर्थवर्णनं कृतं। किञ्चित् नूतनमत्र प्रवेशितं प्रतियोगि वैयधिकरण्यम् इति। किमर्थं तन्निवेशितमित्युक्तौ उक्तम् अव्याप्यवृत्तिसाध्यकस्थले कपिसंयोगी एतद्वृक्षत्वाद् इत्यादि स्थलेषु अव्याप्तिवारणाय प्रतियोगवैयधिकरण्यं निवेशनीयम् इति तस्यापि विवरणं दत्तम्। तस्य निष्कृष्टस्वरूपं तु अत्र उक्तं। वस्तुगत्या तत्र किमपि नास्ति। साध्याभावः इति अस्ति, एवं वृत्तित्वाभावः इति अस्ति अपरम्। एवं साध्याभावः इति यदा उच्यते तदा अभावः सर्वदा सप्रतियोगिकः इति भवति इति पूर्वमपि उक्तमेव। नाम घटस्य अभावः इव प्रकृते साध्यस्य अभावः इति अस्ति। साध्यस्य अभावः एवञ्च तर्हि साध्यं भवति प्रतियोगी, तर्हि साध्यतावच्छेदकं भवति प्रतियोगितावच्छेदकं। यथा प्रतियोगितावच्छेदकधर्मः कश्चित् भवति तद्वत् प्रतियोगितावच्छेदकसम्बन्धोऽपि कश्चित् भवति। केन सम्बन्धेन अभावो नास्ति? यथा भूतले घटो नास्ति इत्युच्यते। केन सम्बन्धेन भूतले घटो नास्ति? समवायसम्बन्धेन इति नाभिप्रेतुं तत्र प्रायः येन सम्बन्धेन भूतले घटः विद्यते तेन सम्बन्धेन भूतले घटो नास्ति इत्याशयः। तर्हि केन सम्बन्धेन भूतले घटो अस्ति? संयोगसम्बन्धेन। अतः संयोगसम्बन्धेन भूतले घटो नास्ति इत्याशयः। तर्हि घटो नास्ति इति अभावस्य प्रतियोगी घटः प्रतियोगितावच्छेदकं घटत्वं भवति। स च भवति धर्मः, प्रतियोगितावच्छेदकः धर्मः। तर्हि प्रतियोगितावच्छेदकः सम्बन्धः कः इत्युक्तौ संयोगः तत्र भवति। एवञ्च प्रतियोगितायां प्रतियोगितावच्छेदक धर्मावच्छिन्नत्वं प्रतियोगितावच्छेदक सम्बन्धावच्छिन्नत्वम् इति द्वयमपि भवति। तदेव प्रकृते उच्यते। साध्यतावच्छेदक सम्बन्धावच्छिन्न साध्यतावच्छेदक धर्मावच्छिन्ना का प्रतियोगिता? साध्यतावच्छेदक धर्मावच्छिन्ना साध्यतावच्छेदक सम्बन्धावच्छिन्ना या प्रतियोगिता, तादृश प्रतियोगिता का प्रतियोगिता कः कः प्रतियोगिता निरूपकः अभावः। सोऽप्यभावः पुनः प्रतियोगी व्यधिकरणः। तदेव प्रतियोगिता केन सम्बन्धेन प्रतियोगी व्यधिकरणः इत्युक्तौ प्रतियोगितावच्छेदक सम्बन्धेन इत्युच्यते। अत्र अहं बहु विवरणम् इदानीं न दास्यामि, अतः तत्र क्लेशः भवति अवगमने। अतः शनैः यदा अग्रे गच्छामः तदा दीपिकादिषु अवश्यं तस्य विवरणं लभ्यते एव। तथा च प्रतियोगि वैयधिकरण्यावच्छिन्न अपि अवच्छिन्नत्वम् अपि तत्र निवेश्यते। तादृश अभावनिष्ठ आधेयतानिरूपित अधिकरणतावन्निष्ठ अधिकरणतानिरूपित वृत्तित्वाभावः इति खलु उच्यते। अवृत्तित्वं नाम वृत्तित्वाभावः। तदेव वृत्तित्वत्वावच्छिन्न प्रतियोगिताकः अभावः इत्युच्यते। तत्रापि धर्मावच्छिन्नत्वं निवेशितमित्यतः इत्येतावता पूर्वपक्षलक्षणम्। इदानीं भवति प्रश्नः, यतः पूर्वपक्षलक्षणमिति किमर्थमिदमुक्तं? सिद्धान्तलक्षणमिति पुनः किं व्यापक किं नियतसाहचर्यं साहचर्यनियमो व्याप्तिः इत्यत्र सिद्धान्तव्याप्तिरभिप्रेता इति तस्य स्वरूपं तु अन्यदेव उक्तं। किमर्थम् एवं रीत्या द्वेधा तत्र व्याप्तिरुच्यते? पूर्वपक्षव्याप्तिः सिद्धान्तव्याप्तिः इत्युक्तौ पूर्वपक्षव्याप्तिरिति कथनेनैव अस्य क्वचित् दोषः अस्ति, अतः इदं त्यज्यते इत्यर्थः।
तर्हि कुत्र सः दोषः इति चेदुच्यते तच्च केवलान्वयिन्यव्याप्तम् इति सिद्धान्तानुसरणं केवलान्वयिनि अव्याप्तम् इत्युच्यते। इदानीम् आदौ केवलान्वयी नाम कः इति ज्ञातव्यम्। केवलान्वयी नाम कः इति चेत् यस्य पदार्थस्य अभावः एव न प्रसिद्ध्यति सः पदार्थः भवति केवलान्वयी। एतादृशः अस्ति वा इति चेत् अस्ति। यथा इदानीं पदार्थत्वम् इत्युच्यते। ज्ञेयत्वं नाम ज्ञानविषयत्वं, प्रमेयत्वं प्रमाविषयत्वं, अभिधेयत्वं नाम अभिधाविषयत्वं, नाम सर्वस्यापि किञ्चित् नाम अस्ति तदेव अभिधेयत्वं नाम। तर्हि अभिधेयत्वं, ज्ञेयत्वं, प्रमेयत्वम् इत्यादयः धर्माः सर्वेपि केवलान्वयिनः, नाम तेषाम् अभावः एव क्वचित् न प्रसिद्ध्यति। किमर्थम्? अभावेपि अयं धर्मः अस्ति, अभावोऽपि ज्ञेयः प्रमेयः एव, अतः अभावेपि ज्ञेयत्वं प्रमेयत्वम् अस्ति एव इत्यतः एते केचन धर्माः केवलान्वयिनः भवन्ति। केवल अन्वयी, अन्वयी नाम किं? भावः इत्यर्थः। अन्वयः नाम भावः, अतः केवलम् अन्वयः भावः एव तेषां विद्यते, न त्वभावः। तथा च येषाम् अभावः न प्रसिद्ध्यति इत्यर्थो लभ्यते। इदानीं येषां पदार्थानाम् अभावः न लभ्यते इत्यनेनैव किं ज्ञातम्? अभावघटितं किमपि तत्र वक्तुं न शक्यते। इदानीं ज्ञेयत्वं वा प्रमेयत्वं वा इदानीं साध्यं यदा साध्यते तर्हि साध्याभावः इति प्रसिद्ध्यति वा तत्र? तदेव उच्यते केवलान्वयी साध्यकानुमितिरित्युच्यते। तादृशस्थलेषु किं भवति? साध्य अभावः एव न प्रसिद्धः, तर्हि पूर्वपक्षव्याप्तिस्तु साध्याभावघटितः अस्ति इत्यतः साध्याभावघटितपूर्वपक्षव्याप्तिः केवलान्वयी साध्यकस्थले न संभवति इत्यतः केवलान्वयी पूर्वपक्षव्याप्तिः त्यज्यते। अतः पूर्वपक्षव्याप्तेः त्यागे इदमेव मुख्यं बीजं भवति। तदेव उच्यते केवलान्वयी तच्च केवलान्वयिनी, तच्च नाम पूर्वपक्ष व्याप्तिश्च केवलान्वयिन्यव्याप्तम् अथवा तल्लक्षणं तत्र अव्याप्तम् इत्यतः सिद्धान्तानुसरणं। सिद्धान्तव्याप्तौ तु पश्यन्तु भाव प्रभृति नाम हेतु व्यापक साध्य सामानाधिकरण्यम् इत्युच्यते। हेतु व्यापकत्व शरीरे यद्यप्यभावः प्रसिद्धः सोऽप्यभावः उदासीन पदार्थस्य अभावः, न तु साध्यस्य अभावः तत्र अभिप्रेतः। साध्यस्य अभावः भवति चेत् तत्र व्यापकत्वमेव न सिद्ध्यति इत्यर्थः। यदि व्यापकत्वमेव न सिद्ध्यति तर्हि व्याप्तिरेव न स्यात् इत्याशयः। एवञ्च अतः सिद्धान्तव्याप्तौ व्याप्तेः तावत् तत्र क्लेशः नास्ति। किं? केवलान्वयी साध्यकस्थले व्यापकसामानाधिकरण्यमेव उच्यते, सर्वमपि भावात्मकमेव अस्ति इति तदेव उच्यते। एतावता व्याप्तेः निरूपणं जातम्। अनन्तरं किमस्ति? व्याप्तिविशिष्टपक्षधर्मता इति पूर्वम् आगतं खलु। इदानीं व्याप्तेः निरूपणं जातं, तदुत्तरम् उच्यते पक्षधर्मता आगतं खलु, तदेव उच्यते। व्याप्यस्य पर्वतादिवृत्तित्वं पक्षधर्मता, व्याप्यस्य पदार्थस्य पक्षवृत्तित्वम् इदमेव पक्षधर्मता, पक्षे विद्यमानता इति उच्यते। व्याप्यस्येति व्याप्यस्य व्याप्तिप्रकारक ज्ञानविशेष्यस्य हेतोरित्यर्थः। तर्हि व्याप्यस्य इत्यस्य विवरणं दीयते। व्याप्तिविशिष्टस्य श्रूयते खलु? आम् आचार्य श्रूयते। एवञ्च व्याप्यस्य इत्यस्य व्याप्तिविशिष्टस्य इत्यर्थः वक्तुं शक्यते। इतोपि तत्र किञ्चित् इतोपि निष्कृष्टतया व्याप्तिविशिष्टस्य इति यदा उच्यते तर्हि तत्र व्याप्तिः प्रकारः हेतुः विशेष्यः इति ज्ञायते। अत एव तस्य विवरणं कथं दीयते? व्याप्यस्य इत्यस्य व्याप्तिप्रकारक ज्ञानविशेष्यस्य, यस्मिन् ज्ञाने व्याप्तिः प्रकारः हेतुश्च विशेष्यं तादृश ज्ञानं किं भवति? व्याप्तिप्रकारक हेतुविशेष्यकं भवति, नाम व्याप्तिनिष्ठप्रकारतानिरूपक हेतुनिष्ठविशेष्यतानिरूपकं भवति। अतः इदानीं तद् ज्ञानं स्वीकृतम्, इदानीं ततः हेतुपर्यन्तम् आगमनं। तथा च कथं भवति? व्याप्तिनिष्ठप्रकारतानिरूपक ज्ञाननिरूपितविशेष्यता यत्र विद्यते सः भवति व्याप्यः इति तस्य निर्वचनं क्रियते। तथा च व्याप्तिप्रकारक ज्ञान विशेष्यस्य हेतोः इत्यर्थः। हेतोः पर्वतादिवृत्तित्वं, पर्वतादिवृत्तित्वं च
पर्वतादि सम्बन्धः इत्यर्थः। वृत्तित्वं तत्र सम्बन्धः इति स्वीकृतः तावदेव। एवञ्च इदमेव प्रकृते पक्षधर्मता नाम इत्युच्यते। एतावता परामर्शस्य निरूपणं जातम्। इदानीम् अनुमितेः विभागः क्रियते। अनुमानं द्विविधं, स्वार्थं स्वानुमिति हेतुः। स्वार्थं परार्थं चेति अनुमानस्य द्विधा विभागः क्रियते। स्वार्थं परार्थं चेति नाम एकं तु कथं भवति इत्युक्तौ स्वार्थं स्वयं तत्र अनुमानं नाम हेतुना अनुमीयते किञ्चित् तत्र तत्र वस्तुगत्या अन्यस्मै अस्माभिर्वक्तव्यम् इत्यादिकं किमपि नास्ति। अस्माभिर्ज्ञायते चेत् तावता फलं लभ्यते, सफलमित्याशयः। कदाचित् कथं भवति इत्युक्तौ अन्यस्मै अस्माभिः निरूपणीयं, बोधनीयम् अथवा साधनीयं किञ्चित् भवति। अयि भोः अत्र इदमस्ति इति अस्माभिरुच्यते चेत् भोः कथमुच्यते इत्यादिकं तत्र आगच्छति। अथवा इदानीम् अस्माभिः बालैः इदानीं पाठ्यते कदाचित् तत्र पश्यन्तु पर्वते धूमः अस्ति, तथा च धूमः अस्ति इत्यनेन तत्र ज्ञायते वह्निरस्ति इति तदा यदा अन्यस्मै परप्रतिपत्त्यर्थमित्यग्रे उच्यते तदेव। अन्यस्य ज्ञानम् अनुमितिर्भवतु इति यदा अस्माभिः यत्नः क्रियते तत्र या अनुमितिर्जायते सा भवति परार्थं। पर अर्थं तस्मिन्नेव अस्ति। परस्य अर्थः नाम तत्र प्रयोजनं कीदृशं प्रयोजनम्? अनुमिति उत्पत्तिरेव प्रयोजनं। स्वार्थं स्वस्य अनुमिति उत्पत्तिरेव प्रयोजनं यस्मात् भवति तत् भवति स्वार्थम् अनुमानं। परस्य अनुमिति उत्पत्तिरेव प्रयोजनं यस्मात् भवति तच्च भवति परार्थम् अनुमानम्। इत्येवं रूपेण अत्र विभागः क्रियते। स्वार्थं स्वानुमिति हेतुः इति। स्वार्थं स्वानुमिति हेतुः। अनन्तरं तथा हि स्वयमेव भूयो दर्शनेन तस्यैव निरूपणं क्रियते। स्वयमेव भूयो दर्शनेन यत्र धूमस्तत्राग्निरिति महानसादौ व्याप्तिं गृहीत्वा। स्वयमेव सः सदा सर्वदा गृहे पश्यति। नाम इदं किञ्चित् पूर्वकाले रचितमित्यतः ज्ञातव्यं यत् तदानीं ग्यास् स्टव् इत्यादिकं नासीत्। अतः काष्ठैः एव पच्यते स्म। काष्ठैः अङ्गारकैः वा अङ्गारकेषु वा पच्यते स्म। तथा च महानसं नाम किचन् अस्ति, नाम पाकशाला अस्ति। तथा च महानसे सर्वदा काष्ठानां तथा च धूमस्य सर्वदा तत्र इदं भवत्येव। अतः बाल्यप्रभृति सर्वैः ज्ञायते महानसे धूमः भवति इति। धूमः किमर्थमस्ति इत्युक्तौ तत्र वह्निरस्ति इत्यतः इति बहुधा तत्र पश्यति सः धूमः अस्ति, यत्र धूमः तत्र अग्निरिति सः पश्यति। तदेव उच्यते भूयो दर्शनेन। भूयो दर्शनं नाम बहुवारं दर्शनमित्याशयः। तत्र पश्यति, स्वस्मिन् गृहे पश्यति, स्वस्य गृहे पश्यति, अथवा अन्यस्य गृहे वा पश्यति। यत्र क्वापि सः यदा वा भवति पश्यति धूमं यदा वा पश्यति सः सर्वदा तत्र वह्निमपि पश्यति। इत्यतः यत्र यत्र धूमस्तत्र अग्निः। किन्तु विपरीतं तु न पश्यति। यत्र यत्र वह्निः तत्र धूमः इति नास्ति। नाम न पश्यति इत्यनेन एवमपि ग्रहणं तस्य स्यात्। इदानीम् अत्र प्रश्नः एवं भवेत्, यत्र धूमः तत्र अग्निरित्येव किमर्थं तस्य ग्रहणं भवेत्, यत्र वह्निः तत्र धूमः इत्यपि ग्रहणं भवेत् खलु इति आशंका स्यात्। किन्तु अस्य ज्ञानस्य कदाचित् विघटनं संभाव्यते। अयोगोलकादिषु तस्य विघटनं संभाव्यते। किन्तु यत्र धूमः तत्र अग्निरिति ज्ञानस्य तु विघटनं कदापि न संभवति। अतएव तदेव स्वीक्रियते प्रकृते। तथा च स्वयमेव भूयो दर्शनेन यत्र धूमस्तत्राग्निरिति महानसादौ व्याप्तिं गृहीत्वा। महानसादौ व्याप्तिं गृहीत्वा कयोः वह्निधूमयोः मध्ये व्याप्तिं गृहीत्वा पर्वतसमीपं गतः। कदाचित् सः अरण्ये अथवा पर्वतसमीपं गतवान्। तत्र पर्वतसमीपं तद्गते च अग्नौ सन्दिहानः। तत्र अग्नौ सन्दिहानः इति अपि अपेक्षितः। अग्नौ सन्दिहानः नाम तस्य अग्निविषयक संशयः अस्ति। अग्निरस्ति वा न वा पर्वते। पर्वतसमीपं गतः, पर्वते च वह्नौ तस्य संशयः। तत्र वह्निरस्ति वा न वा इति तस्य निश्चयः नास्ति। संशयः सर्वदा भवेन्न वा इति तु अन्यत्, निश्चयस्तु तस्य नास्ति तत्र वह्निरस्ति इति। तदवस्थायां तादृश्याम् अवस्थायां पर्वते धूमं पश्यति, व्याप्तिं स्मरति। इदानीं पर्वते धूमं दृष्टवान्। इदमेव पक्षधर्मता ज्ञानम् इत्युच्यते। पक्षे विद्यमानता, कस्य हेतोः विद्यमानता। पर्वते धूमं पश्यन्, पर्वते धूमं दृष्टवान्, तेन तस्य व्याप्तेः स्मरणं भवति। यत्र धूमस्तत्राग्निरिति व्याप्तिं स्मरति, यत्र धूमस्तत्राग्निरिति।
अत्रैव एकः न्यायः उच्यते एकसम्बन्धिज्ञानम् अपरसम्बन्धिस्मारकम् इति। यथा च धूम पर्वते धूमदर्शनम् इति एकसम्बन्धि, तत्र अपरसम्बन्धः नाम सम्बन्धः सर्वदा द्विनिष्ठः भवति। अतः व्याप्तिः कयोर्मध्ये, वह्निधूमयोर्मध्ये। तथा च व्याप्तिः व्याप्तेः व्याप्त्या विशिष्टं वह्निरपि भवति, धूमः तु व्याप्तिनिरूपकं भवति इत्यतः उभयोः अपि व्याप्तिसम्बन्धित्वम् इति उभयोरपि विद्यते। तथा च एकं सम्बन्धि, किं तत् सम्बन्धी? धूमः, तत्र एकसम्बन्धि व्याप्तिविशिष्टं, विशिष्टः धूमः तत्र। तद्दर्शनेन द्वितीयस्य सम्बन्धे अस्य नाम एकस्मिन् पार्श्वे विद्यमानस्य दर्शनेन अपरस्मिन् पार्श्वे विद्यमानस्य स्मरणं भवति इत्येवं रीत्या अस्ति। सम्बन्धविशिष्टतया तस्य स्मरणं भवति। तर्हि धूमदर्शनेन तस्य व्याप्तेः स्मरणं भवति। यत्र धूमस्तत्राग्निरिति व्याप्तेः। इदम् एकसम्बन्धिज्ञानम् अपरसम्बन्धिस्मारकमिति बहुवारम् अस्माकं बहुत्र जीवने अस्माभिः अनुभूयते। यथा वा किमपि इदम् एवं स्वीकुर्मः। एवम् अस्तु, एवं कस्यचित् एवं भवति खलु, विलक्षणं किञ्चित् आभरणं वा किमपि हस्ताङ्गुलीयकं वा किमपि विलक्षणं किञ्चित् भवति, तत् अस्माकं ये बान्धवाः भवन्ति तेषु एकः एव तादृशं किञ्चित् आभरणं धरति इति भवता सर्वदा दृष्टं। तादृशं धरति सः। कदाचित् तद् केवलम् आभरणमेव दृष्टम्, आभरणविशिष्टः पुरुषो न दृष्टः। तदा आभरणदर्शनेन तद् विशिष्टः पुरुषोऽपि भो इदं तस्य अस्ति खलु आभरणम् इति झटिति तस्य पुरुषस्य सम्बन्धः। किमर्थं? यत्र यत्र तदाभरणं तत्र तत्र सपुरुषः इति पूर्वं भवता व्याप्तिर्गृहीता, अतः तस्य दर्शनेन इदं तस्यैव खलु इति अवश्यं भवति। अन्यथा कदाचित् अथवा कदाचित् सजातीयदर्शनेन अपि किमपि दृष्टं, भो एतत् सम्बद्धं तस्य सकाशे एतत् सदृशं वस्तु तस्य सकाशे अस्ति खलु इत्येवं रूपेणापि कदाचित् स्मरणं भवति। अत्र सर्वत्रापि एकसम्बन्धिज्ञानम् अपरसम्बन्धिस्मारकम् इति न्यायः सर्वत्र अत्र घटते, नाम सम्भवति। तदेव प्रकृते पर्वते धूमन् पश्यन् व्याप्तिं स्मरति। तथा च किं जातम्? आदौ पक्षधर्मता ज्ञानं नाम हेतोः दर्शनं। हेतोः कुत्र दर्शनं? पक्षे दर्शनं। नाम यत्र अनन्तरं साध्यं सिद्ध्यति तत्र आदौ हेतोः दर्शनम् अपेक्षते। इदं तत्र प्रयोजकं। पक्षे हेतोः दर्शनेन अनन्तरं व्याप्तिस्मरणानन्तरं क्रमशः तस्मिन्नेव पक्षे साध्यमस्ति इति सिद्ध्यते, निश्चीयते, अनुमितिः जायते। तदनन्तरं वह्निव्याप्य धूमवान्। एतावत्पर्यन्तं कियत्पर्यन्तं जातं? पर्वतो धूमवान् इति पर्वपक्षे हेतुसम्बन्धः ज्ञातः। तदुत्तरम् एकसम्बन्धिज्ञानम् अपरसम्बन्धिस्मारकमिति रीत्या व्याप्तेः स्मरणं जातं। तदुत्तरं परामर्शः जातः। परामर्शो नाम किं? व्याप्तिविशिष्टपक्षधर्मताज्ञानं परामर्शः। व्याप्तेः यतः किमर्थं? व्याप्तेः स्मरणं जातं, पूर्वं पक्षधर्मताज्ञानं च अस्ति। एतद्वयविशिष्टं ज्ञानमेव खलु परामर्शो नाम। तथा च धूमवान् पर्वतः इति पक्षधर्मताज्ञानं, तेन च धूमो वह्निव्याप्यः इति व्याप्तिज्ञानं जायते। तदुत्तरम् आभ्यां द्वाभ्यामपि ज्ञानाभ्यां वह्निव्याप्य धूमवानयं पर्वतः इति परामर्शः उत्पद्यते। तेन च पर्वतो वह्निमान् इत्यनुमितिर्भवति। तदनन्तरं वह्निव्याप्य धूमवानयं पर्वतः इति ज्ञानमुत्पद्यते। अयमेव लिङ्गपरामर्श इत्युच्यते। परामर्शस्यैव अन्या संज्ञा भवति लिङ्गपरामर्शः इति। तदेव उच्यते लिङ्गपरामर्श इत्युच्यते। तस्मात् पर्वतो वह्निमान् इति अनुमितिरुत्पद्यते इति। तदेतत् स्वार्थानुमानम् इति। अयमेवेति लिङ्गपरामर्शमपेक्ष्य पुल्लिङ्गनिर्देश तस्मात् लिङ्गपरामर्शादेवेत्यर्थः तदिति। तादृशलिङ्गपरामर्श ज्ञानमित्यर्थः। तदेतत् स्वार्थानुमानं भवतु। एवमेव लिङ्गपरामर्शः एव स्वार्थानुमानम्। एतादृशस्थले नाम यत्र यदा स्वस्य ज्ञानं जातं तादृशस्थले
स्वार्थानुमानं लिङ्गपरामर्शः एव स्वार्थानुमानं भवति इति। एतावत्पर्यन्तम् अवगतं वा? संशयः किमपि अस्ति वा? अवगतम् आचार्य। अनन्तरं किमस्ति? द्वितीयं परार्थानुमानं। यत्तु तस्य निरूपणं क्रियते, यत्तु स्वयमेव धूमादग्निमनुमाय परप्रतिपत्त्यर्थं पञ्चावयववाक्यं प्रयुङ्क्ते तत्परार्थानुमानम् इति। नाम स्वयमेव धूमादग्निमनुमाय पूर्वोक्तरीत्या स्वयं तस्य कदाचित् पर्वते धूमदर्शनेन व्याप्तिस्मरणद्वारा परामर्शद्वारा च पर्वतो वह्निमानित्यनुमतिर्जाता। अतः सः तदनन्तरं यदा कदापि वा पर्वते धूमं पश्यति तदानीं सः झटिति तत्र पर्वतो वह्निमान् इत्यत्र अनुमितिरेव, नाम तत्र वह्निरस्ति इति तस्य निश्चयः, अनुमित्यात्मकः निश्चयः जायते इति अस्ति। किन्तु कदा चित् अन्यः अनेन सह बालः वा तस्य पुत्रो वा कश्चित् आगतवान्, तेन सह गतवान्, तदा तस्मै इदानीं बोधनीयम् अस्ति, भोः अत्र धूमः दृश्यते खलु, अत्र वह्निरस्ति इति, अत्र वह्निरस्ति इति। तर्हि तस्मै कथं बोधनीयमस्ति? तर्हि तत्र युक्त्या प्रतिपादनीयमस्ति। केवलं तत्र धूमः अनेन दृष्टः तावता बालाय वदति चेत् भोः अत्र वह्निरस्ति इत्युक्तौ सः हसति। किमर्थं? वह्निरस्ति इति कथं वक्तुं शक्यते? किमर्थं तत्र वह्निर्न दृश्यते? नाम इन्द्रियेण तत्र वह्निरस्ति इति न ज्ञायते, किन्तु भवता कथं वा तत्र वह्निरस्ति इत्युच्यते इति भवति। अतः तस्मै कथं वक्तव्यं? तत्र काचन रीतिर्भवति, युक्त्या तत्र किञ्चित् प्रतिपादनीयम्। अतः किमुच्यते? ततः तस्य परप्रतिपत्त्यर्थं स्वयमेव धूमादग्निमनुमाय, स्वयमेव धूमात् धूमरात्मक लिंगात् लिंगज्ञानात् लिंगदर्शनात् अग्निमनुमाय अग्निविषयक वह्निविषयक अनुमितिर्जाता। तदुत्तरम् अग्निमनुमाय परप्रतिपत्त्यर्थं परपुरुषस्य प्रतिपत्तिः नाम ज्ञानम् अथवा प्रकृते निश्चयः अनुमितेः उत्पादनार्थं निश्चयोत्पादनार्थं पञ्चावयववाक्यं प्रयुङ्क्ते। एवं रीतिः कयाचित् रीत्या खलु बोधनीयमित्युक्तं, सा रीतिः एव पञ्चावयववाक्येन तत्र बोध्यते। तत्र अवयववाक्यानि अवयवशब्देन तेषां प्रयोगः। एतादृश पञ्च अवयववाक्यानां समुदायस्यैव न्यायः इति संज्ञा भवति। तथा च पञ्चावयववाक्यं प्रयुङ्क्ते यदा प्रयुज्यते तत् परार्थानुमानं, तदा परार्थानुमानं भवति। यथा पर्वतो वह्निमान्, आदौ पर्वतो वह्निमान् इति कथयति। तर्हि कस्मात् इति भवति हेतुः, हेतोः जिज्ञासा भवति। कथं भवता पर्वतो वह्निमान् इति वक्तुं शक्यते इति चेत् धूमवत्वात् अथवा धूमात् धूमवत्वात् इति द्वितीयः। प्रथमवाक्यस्य प्रतिज्ञा इति संज्ञा, द्वितीयवाक्यस्य हेतुरिति संज्ञा। धूमात् इत्यस्य हेतुरिति संज्ञा। यो यो धूमवान् ससोऽग्निमान् यथा महानसः, अस्य उदाहरणवाक्यमिति संज्ञा। यो यो धूमवान् ससोऽग्निमान् यथा महानसः इति। यो यः धूमवान् स सर्वोऽपि वह्निमान् यथा महानसः इति अत्र नाम कथं भवति इदानीं पश्यतु। पर्वतो वह्निमान् इत्यादौ प्रतिज्ञा कृता, तस्य प्रश्नः उत्पन्नः कस्मात्, कथं भवता वक्तुं शक्यते? धूमात् इति हेतोः प्रदर्शनं कृतं। भवतु धूमात्, धूमात् कथं वह्निमान् इति भवता वक्तुं शक्यते? नाम धूमवह्न्योः तत्र सम्बन्धः, अविनाभावसम्बन्धः कश्चिदस्ति इति खलु वक्तव्यम्। अतः तर्हि कथं धूमात् कथं वह्निरस्ति इति ज्ञायते इति प्रश्नः भवति। तादृशप्रश्नस्य शान्त्यर्थम् अथवा आकाङ्क्षायाः शान्त्यर्थम् उदाहरणवाक्यस्य प्रयोगः। यो यो धूमवान् स सोऽग्निमान् यथा महानसः। यत्र यत्र धूमः तत्र वह्निरिति महानसे मया दृष्टम्, अतः तद्वदेव। तर्हि भवतु महानसे खलु तु दृष्टं, प्रकृते कथम् इति चेत् तथा चायं, तथा च अयमपि पर्वतः तादृशः, नाम वह्नि व्याप्तिर्ज्ञाता। उदाहरणेन यो यो धूमवान् ससोऽग्निमान् यथा महानसः इत्युदाहरणवाक्येन व्याप्तिः ज्ञाता। व्याप्तिर्ज्ञाता चेत् तादृश व्याप्ति विशिष्ट हेतुः अपि प्रकृते पर्वते नाम प्रकृतपक्षे अस्ति इति बोधनीयं। तदर्थम् उपनयवाक्यस्य प्रयोगः क्रियते। तथा चायं नाम वह्निव्याप्य धूमवान् अयमपि पर्वतः। वह्निव्याप्य धूमवान् अयं पर्वतश्चेत् चेत् किं कथं तेन किं सिद्ध्यति इति चेत् तस्मात् तथा तथा तस्मात् तथा इति पञ्चवाक्यम् अन्तिमं वाक्यं भवति निगमनम् इति। उपनयोत्तरं निगमनम् इति वाक्यं भवति। तेन तस्मात्, तस्मात् कारणात् धूमवान् अयं पर्वतः नाम
हे हे धूमाद् वह्निमानयं पर्वतः इति प्रतिज्ञावाक्ये मया यदुक्तं तदेव निगमनवाक्येऽपि साधितं भवति इत्यनेन अनया प्रक्रियया अत्र किं ज्ञायते इयमेव प्रक्रिया इदानीमपि अस्मिन्नव सम्प्रत्यपि काले यत्किमपि वा सैन्टिफिक् किं निरूपणमित्युच्यते खलु तस्य सर्वस्यापि सर्वत्रापि एतादृशी एव रीतिर्भवति सर्वत्र। यतः किमर्थम् इदम् अत्यन्तं युक्तियुक्तमस्ति, सर्वत्र एते प्रश्नाः भवन्त्येव। अतः आदौ प्रतिज्ञा नाम अस्माकं यः सिद्धान्तः तदुच्यते, तदुत्तरं तस्य उपोद्बलक हेतुरुच्यते, तदुत्तरं हेतोः उपष्टम्भकयुक्तयः उच्यन्ते, पुनः प्रकृतस्थले तस्य अन्वयः, तेन च पुनः प्रतिज्ञायाम् आदौ यदुक्तं तस्य दृढनिश्चयः, तथा च स्थूणानिखनन्यायेन पुनः तस्यैव निरूपणम् इत्ययमेव रीतिः सर्वत्र शास्त्रेषु यस्य कस्यापि अपूर्वस्य विषयस्य प्रतिपादने इयमेव रीतिः इदानीमपि काले किम् अनुस्रियते। यथा पर्वतो वह्निमान् धूमवत्वात् यो यो धूमवान् ससोऽग्निमान् यथा महानसः तथा चायं तस्मात् तथा इति पञ्च तदेव तेषामेव प्रतिज्ञा हेतु उदाहरण उपनय निगमन इति निगमनम् इति प्रतिज्ञा हेतु उदाहरणोपनय निगमनानि पञ्चावयवाः इति अग्रे आगमिष्यति। एवं रीत्या पञ्चावयववाक्यैः यदा तत्र किञ्चित् अस्ति इति साध्यते तदानीम् अत्र सिद्ध्यति इदं यदभीप्सितं तद् सिद्ध्यति इति आगतम्। अनेन वाक्येन प्रतिपादिताल्लिङ्गात् परोऽप्यग्निं प्रतिपद्यते, परः अपि अग्निं वह्निं प्रतिपद्यते जानाति, नाम तस्यापि अनुमितिर्भवति इति उच्यते। तस्यैव पञ्चावयव अनुमानवाक्यमित्यर्थः परार्थानुमानं नन्विदमसङ्गतं भवतु। इदम् अग्रे अग्रे पश्यामः। एतावत्पर्यन्तं भवतु। प्रश्नाः सन्ति वा केऽपि? अवगतं, परन्तु किञ्चित् कन्फ्यूजन् अस्ति तत्र वाक्यप्रयोगविषये। मम अहं प्रतिदिनं लिखन् अस्मि किञ्चित् किञ्चित्। तत्र पञ्चावयववाक्यविषये इतः पूर्वं भवता उक्तं पक्षधर्मता ज्ञानं तत् प्रति लिखितं। अयमपि तदा प्राक्टिस् करणीयं। तथा एवम् एवम् अनन्तरं नाम इदानीम् एतावत्पर्यन्तं पञ्चावयवानां समग्रं निरूपणं न जातमस्ति। तत्र पूर्वं भवता किञ्चित् तत्र लैपटॉप मध्ये तत् स्टेप् कृत्वा दत्तं, तत् बहु उपयोगं भवति। पुनः पुनः तत्र यूट्यूब मध्ये दृष्ट्वा एवं गन्तव्यम् इति महान् उपकारः जायते भवद्भिः अस्माकं भवता। महान् धन्यवादः। तर्हि पुनः मंगलवासरे पुनः